वितन्त्री माहेन्द्री विदधरति सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति तत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणमसनाद्याहुतिविधिः प्रणामः संवेश सुखमखिलमात्मार्पणदृशा सपर्यापर्याय समभवतु यन्मे विलसितम् सुधामप्यस्वाद्य प्रतिभयजरा मृत्युहरिणीम् विपद्यन्ते विश्वे विदिशदमिहाद्या करालं यच्छ्रेणं कवति तवता कालकलना न शम्भो तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरकैटभविदा कठोरे कोटीरे स्खलसि जहि जम्बारि मकुटम् प्रणम्रे स्वेतेषु प्रसवमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोऽभिर्विजयते स्वदेहोद्भूताभिः गुणिभिः अणिमाद्याभिरमरा विषेदे नित्ये त्वामहमिति सदा भावयति यः हिमाचर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिं चतुष्षष्ट्यातन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तः सिद्धिप्रसव परतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्ति काम क्षितिरदरविस्रीतकिरणः स्मरोऽहं सश्चक्र तदनुज परामारहरया अवीमुल्येकापि शिशुभिरवसाने सुघटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं हृदयमिदमादौ तव मनोः निरायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चन्तामणिगुणनिबद्धाक्षबलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुगयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषाशेषि तयमुभयसाधारणतया स्थितः सम्बुद्धोऽहं समरसपरानन्दपरयोः मनस्त्वं यो मत्वं मरुदसि मरुत्सारतीरसि तमापस्त्वं भूमिस्त्वमयि परिणताय रहि परम् त्वमेवास्मात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि बालोकभुवने।